श्रीमद् वाल्मीकि रामायणं किष्किन्धाकाण्डं एकोनत्रिंशः सर्गः विषयमासक्त्या विस्मृत रामकार्यमतः शरदागमेपि सुहृत् कार्योदासीनं सुग्रीवं रामगुणान् वर्णनपूर्वकं स्मारयन् हनुमान् सीतान्वेषणार्थं सैन्यसमानयने प्रेरयति। प्रबुद्धः सुग्रीवः सकलकपिबलानयनार्थं दूतप्रेषणे नीलं नियुङ्क्ते। समीक्ष्य विमलं व्योम गतविद्युद्बलाहतं बलाहकं सारसाकुलसङ्गुष्टं रम्यज्योत्सनानुलेपनं समृद्धार्थं च सुग्रीवं मन्दधर्मार्थसङ्ग्रहम् अत्यर्थं च चासतां मार्गम् एकान्तगतमानसं निवृत्तकार्यं सिद्धार्थं प्रमदाभिरतं सदा प्राप्तवन्तमभिप्रेतान् सर्वानेन मनोरथान् स्वां च पत्नीमभिप्रेताम् तारां चापि समीप्सितां विहरन्तम् अहोरात्रं कृतार्थं निगतज्वरं क्रीडन्तमिव देवेशं गन्धर्वाप्सरसां गणैः मन्त्रिशून्यस्तकार्यं च मन्त्रिणामनवेक्षकम् उत्तिन्नराज्यं सन्देहं कामवृत्तमिव स्थितं निश्चितार्थोऽर्थ तत्त्वज्ञः कालधर्मविशेषतः विशेषवित् प्रसाद्यवाक्यैर्विविधैर्हेतुमद्भूर्मनोरमैः वाक्यविद्वाक्यतत्त्वज्ञं हरीशं मारुतात्मजः हितं तथ्यं च पथ्यं च सामधर्मार्थनीतिमत् प्रणयप्रीतिसंयुक्तं विश्वासकृतनिश्चयं हरीश्वरमुपागम्य हनुमान् वाक्यमब्रवीत् राज्यं प्राप्तं यशश्चैव कौलीश्रीरभिवर्धिता मित्राणां सङ्ग्रह शेषस्तद्भवान् कर्तुमर्हति यो हि मित्रेषु कालज्ञः सततं साधु वर्तते तस्य राज्यं च कीर्तिश्च प्रातपश्चापि वर्धते यस्य कोशश्च दण्डश्च मित्राण्यात्मा च भूमिप समान्येतानि सर्वाणि स राज्यं महत अश्नुते तद्भवान् वृत्तसम्पन्नः स्थितः पतिनिरस्त निरत्यवे निरत्यये मित्रार्थमभिनीतार्थं यथावत् कर्तुमर्हति संत्यज्य सर्वकर्माणि मित्रार्थे यो न वर्तते सम्भ्रामि विकृतोत्साहः सोऽनर्थेनावरुध्यते यो हि कालद्यतीतेषु मित्रकार्येषु वर्तते स कृत्वा महतोऽप्यर्थान्न मित्रार्थेन युज्यते तदितं मित्रकार्यं नः कालातीतमरिन्दम क्रियतां राघवैस्तत् वैदेह्या परिमार्गणम् तदितं वीरकार्यं ते कालातीतमरिन्दम न च कालमतीतं ते निवेदयति कालवित् त्वरमाणोऽपि स प्राज्ञस्तव राजन् वशानुगः कुलस्य हेतुस्फीतस्य दीर्घबन्धुश्च राघवः अप्रमेयप्रभावश्च स्वयं च प्रतिमो गुणैः तस्य त्वं कुरु वै कार्यं पूर्वं तेन कृतं तव हरीश्वर कपिश्रेष्ठानाज्ञापयितुमर्हसि न हि तावत्
तावत् भवेत् कालो व्यतीतश्चोदनाद्रुते चोदितस्य हि कार्यस्य भवेत् कालव्यतिक्रमः अकर्तुम् अकर्तुरपि कार्यस्य भवान् कर्ता हरीश्वर किं पुनः प्रतिकर्तुस्ते राज्येन च वधेन च शक्तिमानाति विक्रांतो वानरश् वानरक्षगणेश्वर कर्तुं दाशरते प्रीतिमाज्ञायां किं नु सज्जसे कालं कामं कलुषरैः शक्तः सुरासुरमहोरगान् वशे दाशरथिः कर्तुं त्वत्प्रतिज्ञामवेक्षते प्राणत्यागविशाङ्केन कृतं तेन महत्प्रियं तस्य मार्गाम वैदेहीं पृथिव्यामपि चाम्बरे वेदे देवदानव गंधर्वा असुरा समरुद्गणाः न च यक्षा भयं तस्य कुर्युः किमिव राक्षसाः तदेवं शक्तियुक्तस्य पूर्वं प्रतिकृतस्तथा रामस्य अर्हसि पिङ्गे पिङ्गेश कर्तुं सर्वात्मना प्रियम् नादस्तादवनो नात्सु गतिर्नो परिचाम्बरे कस्याचित् सज्जते स्माकं कपीश्वर तवाज्ञया तदाज्ञापय कं कः किं ते कुतो वापि व्यवस्यतु हरयो हयप्रदृश प्रदृश्यास्ते सन्ति कोट्य ग्रतो ग्रतो नघ तस्य तद्वचनं श्रुत्वा काले साधु निरूपितं सुग्रीव सत्त्वसम्पन्नश्चकार मतिमुत्तमां सन्धिदेशातिमति मतिमान् नीलं नित्यकुतोद्यमं दिक्षु सर्वासु सर्वेषां सैन्यानामुपसङ्ग्रहे यथा सेना समग्रामे यूतपालाश्च सर्वशः समागच्छन्त्यसङ्गेन सेनाग्रेण तथा कुरु सेनाग्रेण तथा कुरु ये त्वन्तपालास्प्लवगाः शीघ्रगा व्यवसायिनः समानयन्तु ते शीघ्रं त्वरिता शासनान् मम स्वयं चानन्तरं कार्यं भवानेवानुपश्यतु पञ्चरात्राद्धूत्वं यः प्राप्तुयादिह वानर तस्य प्राणान्धिको दण्डो नात्र कार्या विचारणां हरीश्च वृद्धानुपपयातु मा साङ्गदो भवान् ममाज्ञामदि कृत्य निश्चितम् इति व्यवस्थां हरिपुङ्गवेश्वरो विदाय वेश्म प्रविवेश वीर्यवान् इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये किष्किन्धाकाण्डे एकोनत्रिंशः सर्गः।